श्री ललिता पञ्चरत्नं प्रातः स्मरामि लितावदनारविन्दं बिम्भाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमधोज्ज्वलफालदेशं प्रातर्भजामि लिताभुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाम् गदशोभमानाम् पुण्ड्रेक्षुचापकुसुमेषु शृणीर्धधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्ठधाननिरतम् भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवाम् ललिताम् भवानीम् त्रयम् च वेद्यविभवा करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूता विद्येश्वरीम् निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगताम् जननी परेति वाग्धेवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदम् ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्न विद्याम् श्रियं विमलसौख्यमनन्तकीर्तिम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्री श्री ललिता, श्री ललिता कृतौ नाम स्तोत्रम् अगस्त्य उवाच वाजीवक्त्रमहाबुद्धे पञ्चविंशतिनामभिः ललिता परमेशान्या देही कर्णरसायनम् हयग्रीव उवाच सिंहासनेशीलितामहाराज्ञी पराङ्कुश चापिनी त्रिपुरा चैव महात्रिपुरसुन्दरी चक्रनाथा च साम्राजीचक्रिणी तथा चक्रेश्वरी महादेवी कामेशी परमेश्वरी कामराजप्रिया कामकोटिका, चक्रवर्तिनी महाविद्या शिवानङ्गवल्लभा सर्वपाटला कुलनाथां न्यायनाथा सर्वां न्यायनिवासिनी शृङ्गारनायिका चेति पञ्चविंशतिनामभिः स्तुवन्ति ये महाभागां ललितां परमेश्वरीं ते प्राप्नुवन्ति सौभाग्यमष्टौ सिद्धिर्महद्यशः इति श्रीब्रह्माण्डपुराणे ललितोपाख्याने अष्टादशोऽध्याये श्रीललितापञ्चविंशतिनामस्तोत्रम्